मम प्रयाणम्। अहम् एका विप्रुट् अस्मि। मम नाम सुपर्वा। मरुत्वान् मम विशालं वेश्म। मम पितामहस्य नाम ऋत्विक्। मम अनेके सुहृदः सन्ति। एकदा सुपर्वा तस्याः पितामहं ऋत्विजं वदति, अहं जगतः भ्रमणं कर्तुम् इच्छामि। अस्तु, एकाकिनी मा गच्छ। भवत्याः स्वसा सीमा कुत्र अस्ति? स्वस्रा सीम्ना सह गच्छ। एवम् उक्त्वा ऋत्विक् यः बृहन्मरुत्वान् अस्ति ते एकम् आनन्दिननिर्झरं प्रापयति। ततः ते एकं घर्घरं स्रोतः आयातः। यदा स्रोतसः मेलनं सरिता सह भवति तदा ते सरितं सन्तोषेण प्राप्नुतः। सुपर्वणा यस्य दृश्यस्य प्रतीक्षा कृता इदानीं तत् फलितं जातम्। यदा सरिता सह तयोः प्रवहनम् अभवत् तदा तया अतिसौन्दर्यदृश्यानि दृष्टानि। पथि हरितानि तृणानि, बृहन्तः शाखिनः, रमण्यः सुमनसः, पक्वानि फलानि च मनोहराणि दृश्यानि पश्यति। सरिति प्लवमानया सुपर्वणा अग्रे अनेके नृत्यन्तः गायन्तः प्राणिनः पक्षिणः च दृष्टाः। अटवीयाः रमणीयदृश्यैः अहं संहृष्टा अस्मि। आहा, अधुना सरित् कियती विस्तृता जाता। तस्याः गतिः अपि मन्दा जाता। इदानीं समतलम् अस्ति। परिसरः अपि परिवृत्तः। माम् उभयतः तु अनेकानि सद्मानि, अनेके विषः एव सन्ति। अटवीयाः सुगन्धः कुत्र लुप्तः? कः दुर्गन्धः? पश्य पश्य, सर्वत्र अनेके पुंसः, अनेकाः योषितः, अनेके मानवकाः स्नानं कुर्वन्तः सन्ति। वस्त्राणां पात्राणां च प्रक्षालनमपि प्रचलत् अस्ति। अवकरमपि अत्र क्षिपन्ति। अतः एव दुर्गन्धः। एषा स्थितिः अस्ति चेत् परिसरात् सुगन्धः वा आगच्छति? इतः पूर्वं यत् पयः स्फटिकमिव निर्मलमासीत् अधुना मलिनं दृश्यते। तस्य वर्णः अपि इदानीं क्वचित् हरितः, कुत्रचित् पीतः च अस्ति। अग्रे प्रयाणे एकं प्रोषितवत् दृश्यमासीत्। अनेके पृथुरोमानः पयसि प्लवमानाः आसन्। येषाम् उदरं स्थूलीभूतम् आसीत्। चक्षुषां सञ्चारोऽपि न। किमभवत्? एते मृताः। सरितं परितः अनेके यन्त्रागाराः सन्ति। तत्रत्य विषः ततः सर्वम् अवकरं सरिति एव विसृजन्ति, येन पृथुरोमनां मरणं सम्भवति। अहं श्वसितुं न शक्नोमि। प्रतिगच्छावः। अस्तु, माम् अनुगच्छ। ते एकस्य ग्रावणः उपरि निपद्येते। यदा अर्यमणः किरणाः तयोः उपरि पतिताः तदा नभः भूत्वा उपरि उद्गच्छतः। पितामहः ऋत्विक् यः एतयोः अन्वेषणं कुर्वन्नासीत् इमे उन्नीतवान्। पुनः संक्षिप्य विप्रुट् भूत्वा कुटुम्बेन मिलिते। पितामह,
जगति परिसरस्य स्थितिः भयानकी। विषः सरितः अटवीयाः सर्वस्य परिसरस्य प्रदूषणं कुर्वन्तः सन्ति। शाखिनः, प्राणिनः, पक्षिणः, पृथुरोमानः सर्वेपि म्रियमाणाः सन्ति। भवान् किमपि कृत्वा तेषां संरक्षणं कुर्यात्। किञ्चित् कालानन्तरं ऋत्विक् एकं निर्णयं करोति। हे मरुत्वन्तः, मया सह योजयन्तु, विशालम् आकारं स्वीकुर्मः। इदानीम् अस्माभिः अर्धवियत् व्यापितम्। हे विषः, भवन्तः परिसरस्य प्रदूषणं कुर्वन्तः सन्ति, येन प्राणिनां, पक्षिणां, शाखिनां हानिः भवति। एतस्य स्थगनं न भवति चेत् भवतः कर्मणः फलम् अनुभोक्तव्यम्। अलं प्रदूषणेन इदानीं मम तितिक्षायाः सीमायाः पारं जातम्। विषः तु विषः एव, ये कदापि अन्येषां चिन्तनमेव न कुर्वन्ति। सर्वत्र अनावृष्टिः अस्ति। पयसः अभावेन सर्वे विषः पीडिताः सन्ति। इदानीं सर्वेषां विषां प्रत्यक्षीकृतं जातम्। सर्वे विषः अनुतपन्ति। तेषां स्वामी ऋतिक् आसीत्। वयम् अस्माकं दोषं ज्ञातवन्तः। अधुना सरितां प्रदूषणं न कुर्मः। प्राणिनां, पक्षिणां, शाखिनां संरक्षणमपि निश्चयेन कुर्याम। हे भगवन्, क्षम्यता, एकं वा अवसरं ददातु। पितामहेन ते क्षम्यन्ते। वृष्टिः अपि सञ्जाता। गच्छता कालेन सरितः स्रोतांसि जलपूर्णानि स्फटिकमिव निर्मलानि च जातानि। परिसरः हरितमयः भवति। रमणीयाः सुमनसः मधुराणि फलानि च सर्वत्र वर्धमानानि भवन्ति। प्राणिनः, पक्षिणः, पृथुरोमानः कुतूहलेन नृत्यन्तः गायन्तः दृश्यन्ते। विषः अपि वचनानुसारं परिसरस्य संरक्षणं कुर्वन्तः सन्ति। अधुना सुपर्वणः अपरिमितः सन्तोषः जातः। सा इतस्ततः कूर्दन्ती, नृत्यन्ती, चिन्तयति। पुनः अहं कदा जगतः सौन्दर्यं द्रष्टुं गच्छामि? पर्यावरण संरक्षणम् अस्माकं कर्तव्यम्।